श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 58 दावाग्निमोक्षं ऋतुवर्णनम्। त्वयि विहरणलोले बालजालैः प्रलम्ब प्रमथनसविलम्बे धेनवः स्वैरचाराः तृणकुतुकनिविष्टाः दूरदूरं चरन्त्यः किमपि विपिनमैषीकाख्यम् ईशां बभूवुः। अनधिगतनिदाघ क्रौर्यवृन्दावनान्दात् बहिरिदमुपयाताः काननं धेनवस्ताः। तव विरहविषण्णाः ऊष्मलग्रीष्मताप प्रसरविसरदम्भस्याकुला स्तम्भमापुः। तदनु सहसहायैः दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्य सञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवती हि सर्वतोऽग्निर्जजृम्भे। सकलहरितिदीप्ते घोरभाङ्गारभीमे शिखिनि विहतमार्गाः अर्धदग्धा इवार्ताः। अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम्। अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु। क्वनु दवदहनोऽसौ कुत्र मुञ्जाटवी सा सपति ववृतिरेते हन्दभाण्डीरदेशे। जय जय तव माया केयमीशेति तेषां नुतिभिरुदिदहासो बद्धनाना विलासः। पुनरपि विपिनान्दे प्राचरपाडलादिप्रसवनिकरमात्र ग्राह्यघर्मानुभावे। त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजनवदन्तः पङ्कमुच्चोषयन्तम्। तव भुजवदुदञ्जत् भूरि तेजप्रवाहं तव समयमनैषीः यामुनेषु स्थलेषु। तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विगसदमलविद्युत्पीतवासो विलासैः। सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः। कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका कागुभिः स्तोत्रकारी। स्फुटकुडजकदम्बस्तोमपुष्पाञ्जलिं च प्रविदधत् अनुभेजे देवगोवर्धनोऽसौ। अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु। तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। श्रीहरये नमः।